श्री सुंदरबाहुस्तवः श्री वत्सचिह्नमिश्रेभ्यो नमोक्तिमधीमहे यदुक्तयस्त्रयी कंठे यान्ति मंगलसूत्रताम् श्रीमन्तौ हरिचरणौ समाश्रितोऽहम् श्रीरामावरजमुनीन्द्रलब्धबोधः निर्भीकस्ततैः सुन्दरोरुबाहुं स्तोष्ये तच्चरणविलोकनाभिलाषी सुन्दरायतभुजं भजामहे वृक्षशण्डमयमद्रिमाश्रितं यत्र सुप्रथितनूपुरापगा तीर्थमर्थितफलप्रदं विदुः क्वचित्त्वरितगामिनी क्वचन मन्दमन्दालसा क्वचित् स्खलितविह्वला क्वचन फेनिलासारवा पतन्त्यपि किल क्वचित् व्रजति नूपुराह्वा नदी सुसुन्दरभुजा वयं मधुनिपीयमतायसा उददिगमन्दराद्रिमथिमन्थनलब्धभयो मथुररसेन्दिराह्वसुतसुन्दरदो परिघम् अशरणमादृशात्मशरणं शरणार्थिजन प्रवणधियं भजे मतरुषण्डमयाद्रिपतिम् शशधररिङ्खणाढ्यशिखं शिखरप्रकरं तिमिरनिभप्रभूततरुषण्डमयं भ्रमदम् भिदुरितसप्तलोकसुविशृङ्खलशङ्खरवम् वनगिरिमावसन्तमुपयामि हरिं शरणं यत्तुङ्गशृङ्गविनिषङ्गिसुराङ्गनानां न्यस्तोर्ध्वपुण्ड्रमुखमण्डनमण्डितानां दर्पण्यभूद्धृतमपङ्कषशाङ्कपृष्ठं तद्धामसुन्दरभुजस्य मान्वनाद्रिगीं यदीयशिखरागतां शशिकलां तुशाखामृगाः निरीक्ष्य हरशेखरी भवनमामृशन्तस्ततः स्पृशन्ति न हि देवतान्तरसमाश्रिते स्फुटम् स एष सुमहातरुव्रजगिरिः गृहं श्रीपतेः सुन्दरदोर्दिव्याज्ञालम्भनकातरवशानुयायिनि करिणी प्रणयजकलहसमाधिर्यत्र वनाद्रिः स एष सुन्दरतोष्णः स एष सौन्दर्यनिधेर्धृतश्रियः वनाचलो नाम सुधामयत्र हि भुजङ्गराजस्य कुलस्य गौरवात् न खण्डिताः कुण्डलिनः शिखण्डिभिः वृषगिरिरयमच्युतस्य यस्मिन् स्वमतमलङ्घयितुं परस्परेभ्यः खगपतिचरणौ खगाश्चपन्ते भुजगपतेर्भुजगाश्च सर्वैव हरिकुलमखिलं हनूमदङ्घ्रिं स्वकुलपजाम्बवतस्तथैव भल्लाः निजकुलपजटायुषश्च गृध्राः स्वकुलपतेश्च गजा गजेन्द्रनाम्नः वकुलधर सरस्वती विषक्त स्वररसभावयुतासु किन्नरीषु द्रवति दृशदपि प्रसक्तगानासु इह वनशैलतटीषु सुन्दरस्य भृगी गायति हंसतालनिभृतं तत्पुष्णती कोकिलापि उद्गायत्यथ वल्लितल्लजमुखादाश्रं मधुस्यन्दते निष्पन्दस्तिमिताः कुरङ्गततयः शीतं शिलासैकतं सायाह्ने किल यत्र सुन्दरभुजः तस्मिन् वनक्ष्माधरे पीताम्बरं वरदशीतलदृष्टिपातम् आजानुलम्बिभुजमायतकर्णपाशम् श्रीमन्महावनगिरीन्द्रनिवासदीक्षम् लक्ष्मीधरं किमपि वस्तु ममाविरस्तु जनजीवनाप्ययविमुक्तयो यतो जगतामिति श्रुतिशिरस्सु गीयते तदिदं समस्तदुरितैकभेषजं वनशैलसम्भवमहं भजे महां सद्ब्रह्मात्मपदे स्त्रयीशिरसि यो नारायणोक्त्या तथा व्याख्यातो गतिसाम्यलब्धविषयानन्यत्वबोधोज्ज्वलैः निस्तुल्यादिकमद्वितीयममृतं तं पुण्डरीके क्षणं प्रारूढश्रियमाश्रये वनगिरे कुञ्जोदितं सुन्दरं पतिं विश्वस्यात्मेश्वरमिति परं ब्रह्मपुरुषः परं ज्योतिस्तत्त्वं परमपि च नारायणैति श्रुतिर्ब्रह्मेशादींस्तदुदितविभूतींस्तु गृणति यमाहारूढश्रीः स वनगिरिधामा विजयते पृथिव्याद्यात्मान्तं नियमयति यस्तत्त्वनिकरं तदन्तर्यामी तद्वपुरविदितस्तेन भगवान्
saesha swaishwaryam na vidahata shesham managirim samadhyasino no visatuhrdayam sundara bhujaham pratyagatmani kadapya sambhavad bhuma bhumim abhivaktiyam shrutihi tam vanadrinirayam susundaram sundarayat bhujam bhajamahe vandeya sundara bhujam bhujagendra bhoga saktam mahavanagiri pranaya praveenam yam tam vidurdaharam ashtagunopajushtam akashama upanishadishu saraswatishu yat swayatta swarupa sthiti kriti kanije chaniyamya swashesha ananta shesha prapancha sataiha chidiva chidva purvachi shabdaihi विश्वै शब्दै प्रवाच्यो हत वृजिनतया नित्यमेवानवद्यः तं वन्दे सुन्दराह्वं वनगिरिनिलयं पुण्डरीकायताक्षं गुणजं गुणिनो हि मङ्गलत्वं प्रमितं प्रत्युतयत्स्वरूपमेत्य तमनन्तसुखावबोधरूपं विमलं सुन्दरबाहुमाश्रयामः अतिपतितावधिस्त्वमहिमानुभवप्रभवत् सुखकृतनिस्तरङ्गजलधीतनित्यदशम् प्रतिभटमेव हेयनिकरस्य सदा प्रतिमम् हरिमिह सुन्दराह्वमुपयामि वनाद्रितटे सदा षाड्गुण्याख्यैः पृथुलबलविज्ञानशकन प्रभावीर्यैश्वर्यैरवधि विबुधैरेधितदशम् द्रुमस्तोमक्ष्माभृत्परिसरमहोद्यानमुदितम् प्रपद्येऽध्यारूढश्रियमिममहं सुन्दरभुजम् सौशील्याश्रितवत्सलत्वमृदुता सौहार्दसाम्यार्जवैः धैर्यस्थैर्यसुवीर्यशौर्यकृतिता गाम्भीर्यचातुर्यकैः सौन्दर्यान्वितसौकुमार्यसमता लावण्यमुख्यैर्गुणैः देवश्रीतरुषण्डशैलनिलये नित्यं स्थितः सुन्दरः येष्वेकस्य गुणस्य विप्रुडपि वै लोकोत्तरं स्वाश्रयं कुर्यात् तादृशवैभवैरगणितैर्निस्सीमभूमान्वितैः नित्यैर्दिव्यगुणैस्ततोऽधिकशुभत्वैकास्पदात्माश्रयैः इत्थं सुन्दरबाहुमस्मि शरणं यातो वनाद्रीश्वरं सदा समस्तं जगदीक्षते हि यः प्रत्यक्षदृष्ट्या युगपद्भुवाः स्वतः सैदृशज्ञाननिधिर्निधिस्तु नः सिंहाद्रिकुञ्जेषु च कास्ति सुन्दरः ऐश्वर्यतेजोबलवीर्यशक्तयः कीदृग्विधा सुन्दरबाहुसंश्रयाः योऽसौ जगज्जन्मलयस्थितिक्रियाः सङ्कल्पतोऽल्पादुपकल्पयत्यजः यत्कल्पायुतभोगतोऽपि कृशतां यायां न तावत्फलम् येष्वेकस्य तथा विधैः सततजैरम्भोभिरुत्सीमभिः अस्तादाविह संसृता उपचितैश्छन्नं सुसन्नं जनम् सन्नत्या क्षमते क्षणाद्वनगिरिप्रस्थप्रियः सुन्दरः यज्जातीयो यादृशो यत्स्वभावो पादच्छायां संशितो योऽपि कोऽपीम् तज्जातीयस्तादृशस्तत्स्वभावः श्लिष्यत्येनं सुन्दरो वत्सलत्वात् निहीनो जात्या वा वृषभकुशलैर्वा स्वचरितैः पुमान् वै यः कश्चित् बहुदृढमपि स्यादगुणतः श्रयन्तं तं पश्येद्भुजगपतिना तुल्यमपि यो वनाद्रिप्रस्थस्थः समं शरणं सुन्दरभुजान् एकैकमङ्गलगुणानुभवाभिनन्दम् ईदृक्त्विया नित्य सुन्दरदोष्णि कृष्णे ते शतं त्विति नियन्तु मनाः श्रुतिर्वै नैवेशवां मनसगोचर इत्युदाः अब्जपादमरविन्दलोचनं पद्मपाणितलमञ्जनप्रभं सुन्दरोरुभुजमिन्दिरापतिं वन्दिशीयवरदं वनाद्रिगम् कनकमलकताञ्जनद्रवाणां मसनसमुत्थितसारमेलनोत्थं जयति किमपि रूपमस्य तेजो वनगिरिनन्दनसुन्दरोरुबाहोः किन्नु स्वयं स्वात्मविभूषणं भवन् असावलङ्कारैतीरितो जनैः वर्धिष्णुबालद्रुमषण्डमण्डितं वनाचलं वा परितः प्रसाधयन्
सुखस्पर्शैर् नित्यैः कुसुमसुकुमाराङ्गसुखदैः सुसौगन्ध्यैर् दिव्याभरणगण दिव्यायुधगणैः अलङ्कार्यैः सर्वैर् निगदितमलङ्कारैति यः समाख्यानं धत्ते सवनगिरिनाथोऽस्तु शरणम् मकुटमकुटमालोक्तं सचूडालाम स्वलकतिलकमाला कुण्डलैस्वर्ध्वपुण्ड्रैः मणिवरवनमाला हारकेयूरकण्ठ्यैः तुलसीकटककाञ्चीनूपुराद्यैश्च भूषैः असिजलजरथाङ्गैः शाङ्खकौमोदकीभ्याम् अगणितगुणजालैरायुधैरप्यधान्यैः सततविततशोभं पद्मनाभं वनाद्रेः उपवनसुखलीलं सुन्दरं वन्दिषीयम् आजानजस्वगतबन्धुरगन्धरुद्ध ब्राह्म्यद्विदग्धमधुपालिसदेशकेशम् विश्वाधिराज्यपरिबर्हकिरीटराजम् है सुन्दरस्य बत सुन्दरमुत्तमाङ्गम् अन्धं तमस्तिमिरनिर्मितमेव यत् स्यात् तत्सारसाधितसुतं त्वतिवृत्तवार्तम् ईशस्य केशवगिरेरलकालिजालम् तत्तुल्यकुल्यमधुपाढ्यमहावनस्य जुष्टाष्टमेकज्वलदिन्दुसन्निभम् धृतोर्ध्वपुण्ड्रं विलसद्विशेषकम् भुम्नालाटं विपुलं विराजते वनाद्रिनाथस्य समुच्छ्रितश्रिया सुचारुचापद्वय विभ्रमं भ्रुवोः युगं सुनेत्राह्वसहस्रपत्रयोः उपान्तकं वा मधुपावलीयुगं विराजते सुन्दरबाहुसंश्रयम् अदीर्घमप्रेमदुघं क्षणोज्ज्वलं न चोरमन्तःकरणस्य पश्यताम् अनुब्जमब्जं नु कथं निदर्शनं वनाद्रिनाथस्य विशालयोर्दृशोः प्रश्चोतत्प्रेमसारामतरसतुलकप्रक्रमप्रक्रियाभ्यां विक्षिप्तालोकितोर्मिप्रसरणमुषितः स्वान्तकान्ताजनाभ्यां विश्वोत्पत्तिप्रवृत्तिस्थितिलयकरणैकान्तशान्तक्रियाभ्यां देवोऽलङ्कारनामावनगिरिनिलयो वीक्षताभीक्षणाभ्यां प्रेमामृतौघपरिवाहि महाक्षि सिन्धु मध्ये प्रबद्धसमुदञ्चितसेतुकल्पा ऋज्वीषु सुन्दरभुजस्य विभाति नासां कल्पद्रुमाङ्कुरनिभावनशैलभर्तुः व्याभाषिताभ्यधिकनन्दनबन्धनर्धी मन्दस्मितामतपरिस्रवसंस्तवाढ्यम् आभाति विद्रुमसमाधरमास्यमस्य देवस्य सुन्दरभुजस्य वनाद्रिभर्तुः यशोदाङ्गुल्यग्रुवं नमितचिबुकाघ्राणमुदितौ कपोलावद्यापिह्यनुपरततद्धर्षकमकौ विराजेते विश्वग्वितसहकारासवरस प्रमाद्यद्भृङ्गाढ्यद्रुमवनगिरेः सुन्दरहरेः व्यालम्बिकुण्डलमुदग्रसुवर्णपुष्प निष्पन्नकल्पलतिकायमलानुकारम् यत्कर्णपाशयुगलं निगलं धियां नः सोऽयं सुसुन्दरभुजो वनशैलभूषा सदंससंसञ्चितकुन्तलान्तिकावतीर्णकर्णाभरणाढ्यकन्धरः सुबन्धुरस्कन्धनिबन्धनो युवा सुसुन्दरसुन्दरदोरुविजृम्भते व्यूढगूढभुजजत्रुमुल्लसत्कम्बुकन्धरधरं धराधरम् वृक्षषण्डमयभूभृतस्तटे सुन्दरायतभुजं भजामहे मन्दरभ्रमणविभ्रमोद्भटाः सुन्दरस्य विलसन्ति बाहवः इन्दिरासमभिनन्दमन्दनाः चन्दना गुरुविलेपभूषिताः जाकिनङ्कपरिकर्मधर्मिणो भान्ति सुन्दरभुजस्य बाहवः पारिजातविटपायितर्धयः प्रार्थितार्थपरिदानदीक्षिताः सागराम्बरतमालकारणश्यामलर्धय उदारपीवराः शेषभोगपरिभोगभागिनस्तन्निभावनगिरीशितुर्भुजाः अहमहमिकाभाजो गोवर्धनोद्धृतिनर्मणि प्रमथनविधावब्धेर्लब्धप्रबन्धसमक्रियाः अभिमतबहुभावाः कान्ताभिरम्भणसम्भ्रमे
वनगिरिपदेर बाह शुंभंति सुंदर दोरु हरे श्रीमद्वनाद्रिपतिपाणितलाब्जयुग्मं आरूढयोर् विमलशंकर सांगयोस्तु एकोब्जमाश्रितैवोत्तमराजहंसः पद्मप्रियोर्कैव तत्समितो द्वितीयः लक्ष्म्याः पदं कौस्तुभसंस्तुतं च श्रीवत्सभूमिर्विमलं विशालं विभाति वक्षो वनमालयाढ्यं वनाद्रिनाथस्य सुसुन्दरस्य सौन्दर्यामृतसारपूरपरिवाहवर्तकर्तायितं यातः किञ्च विरिञ्चि सम्भवनभूम्यं भोजसम्भूतिभुः नाभिः शुम्भति कुम्भिकुम्भनिभनिर्भातस्तनस्वरूवधू सम्भुक्तद्रुमषण्डशैलवसतेरारूढलक्ष्म्या हरे सुन्दरस्य किल सुन्दरबाहोः श्रीमहातरुवनाचलभर्तुः हन्त यत्र निवसन्ति जगन्ती प्रापितकृषिमतत्तनुमध्यं पिष्टदुष्टमधुकैटभकीटौ हस्तिहस्तयुगलाभसुवृत्तौ राजतः क्रमकुशौ च सदूरू सुन्दरस्य वनभूधरभर्तुः यौवनवृषककुलोद्भेदनिभं नितरां भाति विभोरुभयं जानुशुभाकृतिकं सुन्दरभुजनाम्नो मन्दरमसिताब्धेः चन्दनवनविलसत्कन्दरवृषभपतेः अधोमुखं न्यस्तपदारविन्दयोः उदञ्चितोदात्तसुनालसन्निभे विलङ्घ्य जङ्घे पुनरं हतो दृशौ वनाद्रिनाथस्य सुसुन्दरस्य मे सुसुन्दरस्यास्य पदारविन्दे पादारविन्दाधिकसौ कुमार्ये अतोऽन्यथा ते बिभ्रियात् कथं नु तदासनं नाम सहस्रपत्रम् सौन्दर्यमार्दवसुगन्धरसप्रवाहैः एते हि सुन्दरभुजस्य पदारविन्दे अम्भोजडम्भपरिरम्भणमभ्यजैष्टां तद्वै पराजितमिमे शिरसा बिभर्ति एते ते बत सुन्दरः वयजुषः पादारविन्दे शुभे यन्निर्णे च समुत्थितत्रिपथगा स्रोतस्सु किञ्चित् किल दत्ते सौ शिरसा ध्रुवस्तदपरं स्रोतो भवानीपतिः यस्यास्यालकनन्दिकेति निजगुः नामैव मन्वर्थकम् आम्नाय कल्पलतिकोत्थ सुगन्धिपुष्पं योगीन्द्रहार्दसरसीरुहराजहंसम् उत्पक्वधर्मसहकारफलप्रकाण्डं वन्देयसुन्दरभुजस्य पदारविन्दम् सुसुन्दरास्य तु वामना कृतेः क्रमत्रयप्रार्थिनि मानसे किल इमे पदे तावदिहासहिष्णुनि विचक्रमाते त्रिजगत्पदद्वये सौन्दर्यसारामृतसिन्धुवीची श्रेणीषु पादाङ्गुलिनामिकासु न्यकृत्य चन्द्रश्रियमात्मकान्त्या नखावली शुम्भति सुन्दरस्य यो जातकृषिमामली च शिरसा सम्भावितशम्भुना सोऽयं यच्चरणाश्रयो शशधरो नूनं नखव्याजतः पूर्णत्वं विमलत्वमुज्ज्वलतया सार्धं बहुत्वं तथा यातस्तं तरुषण्डशैलनिलयं वन्दामहे सुन्दरम् यस्याः कटाक्षणमनुक्षणमीश्वराणाम् ऐश्वर्यहेतुरिति सर्वजनीनमेतत् श्रीसेति सुन्दरनिषेवणतो निराहुः तं हि श्रियश्रियमुदाहुदारवाचः दिव्याचिन्त्यमहाद्भुतोत्तमगुणैस्तारुण्यलावण्यक प्रायैरद्भुतभावगर्भसतता पूर्वप्रियैरविभ्रमैः रूपाकारविभूतिभिश्च सदृशीं नित्यानपेतां श्रियं नीलां भूमिमपि दृशीं रमयिता नित्यं वनाद्रीश्वरः अन्योन्यचेष्टितनिरीक्षणहार्दभाव प्रेमानुभावमधुरप्रणयप्रभावः आजस्रणव्यतरदिव्यरसानुभूतिः स्वां प्रेयसीं रमयिता वनशैलनाथः सुन्दरस्य वनशैलवासिनो भोगमेव निजभोगमाभजन् शेष एष इति शेषता कृतेः प्रीतिमानहि पतिः स्वनामनी
वाहनासनमितान चामराद्याकृतिकगपतिस्त्रयीमयः नित्यदास्य रतिदेवयस्य वै ह्येष सुन्दरभुजो वनाद्रिगः वनाद्रिनाथस्य सुसुन्दरस्य वै प्रभुक्तशिष्टाश्यत सैन्यसत्पतिः समस्तलोकैकधुरन्धरः सदा कटाक्षवीक्ष्योऽस्य च सर्वकर्मसु छत्रचामरमुखाः परिच्छदाः सूरयः परिजनाश्च नैत्यगाः सुन्दरोरुभुजमिन्धते सदा ज्ञानशक्तिमुखनित्यसद्गुणाः द्वारनाथगणनाथतल्लजाः पारिषद्यपदभागिनस्तथा मामकाश्च गुरवः पुरातनाः सुन्दरं वनमहीद्रगं श्रिताः ईदृशैः परिजनैः परिच्छदैः नित्यसिद्धनिजभोगभूमिगः सुन्दरो वनगिरेस्तटीषु वै रज्यते सकलदृष्टिगोचरः आक्रीडभूमिषु सुगन्धिषु पौष्पिकीषु वैकुण्ठधामनि समृद्धसुवापिकासु श्रीमल्लतागृहवतीषु यथा तथैव लक्ष्मीधरः सजति सिंहगिरेस्तटीषु आनन्दमन्दिरमहामणिमण्टपान्तः लक्ष्म्या भुवाप्य हिपतौ सह लीलया च निःसङ्ख्यनित्यनिजदिव्यजनैकसेव्यो नित्यं वसन् सजति सुन्दरदोर्वनाद्रौ प्रत्यर्थिनि त्रिगुणकप्रकृतेरसीम्नि वैकुण्ठधामनि पराम्बरणाम्नि नित्ये नित्यं वसन् परमसत्त्वमयेऽप्यतीत योगीन्द्रवाङ्मनस एष हरिर्वनाद्रौ लोकांश्चतुर्दशदधर् किल सुन्दरस्य पङ्क्तिगुणोत्तरितसप्तवृतीदमण्डम् अन्यानि चास्य सुसदृंशि परशतानि क्रीडाविधेरिह परिच्छदतामगच्छन् सुरनरतिर्यगादि बहुभेदकभिन्नमिदम् जगत स चाण्डमण्डवर्णानि च सप्त तथा गुणपुरुषौ च मुक्तपुरुषाश्च वनाद्रिपतेः उपकरणानि नर्मविधयेऽपि भवन्ति विभोः ज्ञानिनः सततयोगिनो हि ये सुन्दराङ्घ्रिपरभक्तिभागिनः मुक्तिमाप्य परमां परे पदे नित्यकिङ्करपदं भजन्ति ते देवस्य सुन्दरभुजस्य वनाद्रिभक्तुः हैशीलवत्त्वमथवाश्रितवत्सलत्वम् ऐषस्वभावमजहद्भिरिहावतारैः यो लञ्चकारजगदाश्रिततुल्यधर्मा सिंहाद्रिनाथ तव वाङ्मनसातिवृत्तं रूपं त्वतीन्द्रियमुदाहरहस्य वाणी एवं च न त्वमिह चेत् समवातरिष्यः त्वज्ञानभक्तिविधयोऽद्यमुधा भविष्यन् ये भक्ता भवदेकभोगमनसोऽनन्यात्मसञ्जीवनाः तत्संश्लेषणतद्विरोधिनिधनाद्यर्थं वनाद्रीश्वरः मध्येण्डं यदवातरस्तुरनराद्याकारदिव्याकृतिः तेनैव त्रिदशैर्नरैश्च सुकरं स्वप्रार्थितप्रार्थनम् श्रीमन्महावनगिरीशविधीशयोस्ते मध्ये तु विष्णुरिति यः प्रथमावतारः तेनैव चेत्तव महिम्निजनाः किलान्धाः त्वन्मत्स्य भावमवगम्य कथं भवेयुः हे देव सुन्दरभुज त्वमिहाण्डमध्ये सौलभ्यतो विसदृशं चरितं महिम्नः अङ्गीकरोषि यदि तत्र सुरैरमीभिः साम्यान्निकर्षपरिपालनमेव साधु इहावतीर्णस्य वनाद्रिनाथ ते निगूहतः स्वं महिमानमैश्वरम् उमापतेः किं विजयः प्रियङ्करः प्रियङ्करावेन्द्रजिदस्त्रबन्धना पुच्छोत्पुच्छनमूर्च्छनोद्धतिधुतव्यावर्तितावर्तवते संवर्तार्णवनीरपूरविलुठत्पाठीन दिव्याकृतेः सिंहाद्रीशनवैभवं तव कथं स्वालक्ष्यमालक्ष्यते पद्माक्षस्य जुगुक्षतोऽपि विभवं लक्ष्मीधराधोक्षज सा चलावटतटाकदीर्घिका जाह्नवीजलधिवर्धितक्षये शृङ्गसङ्गमितनौर्मनोरभूरग्रतोण्डजवपुरुहि सुन्दर
pralaya janira pura paripurita svanilaya vasanna vadana bhramada sharanya bhuta sharanartina ki sharanam bhavan swakripaya chaladu dadhiritam bukalushi kriyadhya gamanastu aprishta vidrita achala kula esha meena tanuratra sundara bhujo vanadri vishayaha swaprishte prashtatri brahmana karanai kincha phanino vikrishti vyakrishti vyati viduta dugdhabdhi chalitaihi avispando nandan vikasadara vinde kshana ruchihi purabhu simhadre priyatamahare kachava vapuhu jagat pralinam punaruddhidhir shataha simhakshitikshin nilayasta sundara puravarahasya taveyam rubara damshrahvayendo kila lakshmalakshita navayuh paspandeya turathavastam shashiravi dishonashnam vishvapya chalata chalasa chalakula nabhascha praschoti kvathitam apipatho naraharau tvaistambhe shumbhadva pushisadihe sundara bhujam aralam patalam tridasha nilayaha prapitalayo dharitri nirdhutaya irapidishaha kamapidisham ajrambishtam bhodihi gumugumiti ghurnan surariboho vibindane vakshasvainaraharau sundara bhujam nakhakra kachaka pradhikrathita daitya vakshasthali samuttharuthirachata achurita bimbitam swam vapuhu vilokya rushitah punah pratimrgendra shankavashat yesha narakesari saiha drishyate sundaraham kshitiryam janisam hritipalanaihi nikirano kirano dharanairapi vanagirisha tavaivasati katham varadavamana bhikshanamarhati bhargavah kila bhavan bhavan pura kundasundaravana chaleshwaram arjunasya baladarpitasya tu chetsyati smarati bahukananam ajnatavatra bhavati viditatraisa dharmam taduttamakilena vanatrinatham anyunamacharitumastika shikshanartham atravatirya kila sundara raghavo bhuhu vanagiripati nishiteti devaihi tripurahara tripuraghna chapabhangat vyagani parasurama darshitasya swakathanushaha parimarsha darshanaccha anavaptamatra kila lipsyate janaihi nachaladdhame tadiha bhoktumishyate anavaptamatra kila nasti ramatat jagati tvaya trinamavaikshi sundara shikarishu vipineshvapyapaka swachato yasu anubhava sirasagnyo dandakaranya vasam tadiha tadanubhutau sabhilashodhya rama shreyasivana girindram sundaro bhuya bhuya upavagata rushandair mandite gandashaila pranibhava dudanto gayi gandharva siddhe vanagiri tata bhumi prastare sundaratvam bhajasi mrugayana anudrava shranti shantim kalyebdheh kila dakshinasya nivasandurottarambho digan daityane kapatatrinachinaitiyam kim vadanti shrutam tatraiveshwaramam bhasam vyajayathah tasmadvanadrishwaram shriman sundarasetu bandhanamukha kridastavadambaram raghukulatilakatvam jatu chityatudhana chalamrgamrgayayam samprasaktah purabhu tadupajanitakhedachedanayadhyagayam madhukaratarushandam rajasehe kimvanadrim he sundaraikatarajanmani krishnabhave dve mataro cha pitaro cha kule api dve ekakshanadanugrihitavatah phalam te neelakulena sadrishi kila rukmani cha tvam hi sundarayadastanandayah putanastanamadastadanukim jirnameva jathare payovisham durcharam varatadatmana sah ashriteshu sulabho bhavan bhavan martyatam yadi jagama sundara astu nama tadulu khale kiyat damabaddhaiti kim tadarudaha sundaror bhujanandanandanaha tvam bhavan bhramara vibhramalakaha mandireshu navanita tallajam vallavidhiyamutavyachuchuraha
kaliyasya pranatam shirasume satkadamba shikaratvameva vam vashtijushtavana shaila sundaram tvatpadabja yugam arpitam yayoho guhitasva mahimapi sundaram tvam pradekimiti shakramakramihi saptaratra madadhaccha kim girim prichatascha suhrudah kimakrudhaham he nandanandana susundara sundarahva brindavane viharatastava vallavi bhihim venudhvani shravanatastaru bhistadavai sagrava virjatu vilaya maho vililyem gayam gayam vanagiripate tvam hi brindavanantaha gopi sanghair viharasiyada sundara vyudhavaho rasarambhotsava bahuvidha prema simanti neenam cetas cetas tava chatutada kanta shamanva bhutam ingitam nimishitam chatavatam ramyam adbhutam adipriyankaram tenakam samukha kita shasanam sundaralpakam abhiprashasyate varanasi dahana paundraka bhauma bhanga kalpadruma harana shankara drumbhanadyaha anyashta bharata valakratanadayaste kridasu sundara bhujashravanamrtani tvam hi sundara vanadrinathaye venkatahvayamahidramurdhani devasevita padambhujadvayaha samshrite vyayatishthase sadam hasti shaila nilayo bhavan bhavan sampratam varadarajasahvayaha ishtamarthamanu kampayadada vishvameva dayatehi sundara madhye kshirapayodhishesha shayane sheshe sada sundara tvam tadvaibhavatmano bhuvibhavat bhakteshu vatsalyatah vishranyakhila netrapatramiha sansahyodbhavayastate shrirange nijadham nishesha shayane sheshe vanadrishvara kalki bhavishyam kalikalkadushitan dushtan asheshan bhagavan hanishyasi sayesha tasya avasarasu sundara prasadhi lakshmisha samakshamevanah idrishastvadavatar sattamahan sarvayeva bhavadashritan janan tratumevana kadachidanyatha tena sundara bhavantamashraye Tvamamananti kavayah karunamrtabdhim Tvameva samshrita janigham upagnam esham Esham vrajannihailo chanako charasvam He sundarahva parichaskarishevanadrim Ashakyam no kinchittavana chanajanasi nikhilam Dayaluhu kshantachasya hamapichanagam sitaritum Kshamotaspachesho khyakatiriti chachudraiti chem Kshamasvaitavanno balamihare sundara bhujam Lankayuddhahatam harim vijasutam shambhukadoshan mrtam Sandipanya bhijam mrtam vijasutam balam shchavaikunthakam Garbham charjuni sambhavam yudadharasvenaivarupenaya Swabhishtam mamamadguroshca dadaseno kimvanatrishvaram Ayodhyakam sapasukitatranamscha jantun Kinkarmanon badakidrishavedanadhyam Sayujya labhya vibhavan nijanitya lokan Santanikanagamayo vanashailanathem Haritavarana bhritya samakvayam Karigirav varadastvam apurvikam Drishamalam bhayayevahi sundara Sputamadascha parashatamidrisham Iha cha deva dadasi paran varan varada sundara sundara durdhara varagirer bhitastatama vasanne nikhila lochana gochara vaibhavaha idamime shrunumo malaya dvajam nripamiha swayamevahi sundara charana satkrita vaniti tadvayam vanagirishvara jatamanurthaha vijnapanam vanagirishvara satyarupam angikurushva karunarnava mamakinam shrirangadhamaniyathapuramesha soham ramanujaryavashakaha parivartishiyam kinchedam cha virincha bhavanavanadrisha prabho sundara
pratyakhyana param mukho varadatam pasyam avasyam kuru sriranga sriyaman vaham pragunayam tvad bhakta bhogyam kuru pratyaksham surirastameva vidadat pratyarthinam prarthanam karunyamrtavaridhe vrishapatehe satyasankalpana Shriman Sundara Yogyata Virahita Anutsariya Sadvatsala Kshamyam Sadhu Janaih Kritam Stunikila Neva Pacharan Kshanat Tadbhogya Manisham Kurushva Bhagavan Shri Rangadhama Shriyam Idam Bhuyo Bhuyah Punarapicha Bhuyah Punarapi Sphutam Vignip Syamitya Gatira Budho Nanya Sharanaha Kritaga dushtatma kalushamati rasmit yanavadehe Dayaya aste patram vanagiripate sundara bhuja Idam bhuyo bhuyah punarapicha bhuyah punarapi Sphutam vignipsya mitya gatira budho nanya sharanaha Kritaga dushtatma kalushamati rasmit yanavadehe Dayaya aste patram vanagiripate sundara bhuja Iti shri sundara bahustava samaptaha